दशमस्कन्धः अथ षट्पञ्चाशत्तमोऽध्यायः 56 चाप्टर् रागम् आनन्दभैरवी। श्रीशुक उवाच सत्राजितस्पतनया पृष्टाय कृतकिल्बिषः स्यमन्तकेन मनिना स्वयमुद्यम्य दत्तवान्। राज उवाच सत्राजितः किमकरोत् ब्रह्मन् सृष्टस्य किल्बिषम् स्यमन्तकः कुतस्तस्य कस्मादत्ता सुता हरेः। श्रीशुक उवाच आसीत् सत्राजितः सूर्यः भक्तस्य परमः सखा प्रीतस्तस्मै मणिं प्रादात् सूर्यः तुष्टस्य मन्तकम् सतं बिभ्रन्मणिं कण्ठे व्राजमानो यथा रविः प्रविष्टो द्वारकां राजन् तेजसा नोपलक्षितः तं विलोक्य जना दूरात् तेजसा मुष्टदृष्टयः दीव्यते अक्षैर्भगवते शशंसुः सूर्यशङ्किताः नारायण नमस्तेस्तु शङ्खचक्रगदाधर दामोदरा रवीन्द्राक्ष गोविन्दा यदुनन्दना एष आयाति सविता त्वां दिदिक्षुर्जगत्पते मुष्टन् गवस्ति चक्रेण नृणां चक्षुंषि दिग्मगुः ननु अन्विच्छन्ति ते मार्गम् त्रिलोक्या विबुदर्शभाः ज्ञात्वाद्य गूढं यदुषो द्रष्टुं त्वां यात्यज प्रभो। श्रीशुकोवाच निशम्य बालवचनं प्रहस्याम्बुजलोचनः प्राहनासौरतिर्देवः सत्राजित्मणिना ज्वलन् सत्राजित् स्वगृहं श्रीमत् कृतकौतुकमङ्गलम् प्रविश्य देवसदने मणिं विप्रेज्ञवेशयत् दिने दिने स्वर्णभारानष्टौ ससृजति प्रभो दुर्भिक्षमार्यरिष्टानि सर्पादिव्यादयो शुभाः न सन्ति मायिनस्तत्र यत्रास्ते अभ्यर्चितो मणिः स याचितो मणिं क्वापि यदुराजाय शूरिना नैवार्थकामुकप्रादात् याज्ञाभङ्गमतर्कयन् तमेकदा मणिं कण्ठे प्रतिमुच्य महाप्रभम् प्रसेनो हयमारुह्य मृगयाभ्यचरद्वने प्रसेनं सहयं हत्वा मणिमाच्छिद्य केसरी गिरिं विषञ्जाम्बवदा निगतो मणिमिच्छदा सोऽपि चक्रे कुमारस्य मणिं क्रीडनकं बिले अपश्यन् भ्रातरं भ्राता सत्राजित् पर्यतप्यत प्रायकृष्टेन निगतो मणिग्रीवो वनं गतः भ्राता मेति श्रुत्वा कर्णे कर्णे जपञ्जनाः भगवान् तदुपसृत्य दुर्यशोलिप्तमात्मनीं राष्टुं प्रसेन पदवीं मन्वपद्यतनागरैः हतं प्रसेनमश्वं च वीक्ष्य केसरिना वने तं चाद्रिपृष्ठे निगतं वृक्षेण ददृशुर्जनाः रक्षराजबिलं भीमं मन्देन तमसा वृतम् एको विवेश भगवान् अवस्थाप्य बले बहिः प्रजाः तत्र दृष्ट्वा मणिश्रेष्ठं बालक्रीडनकं कृतं हर्तुं कृतमदिस्तस्मिन् अवदस्ते अर्भकान्तिके तम पूर्वं नरं दृष्ट्वा धात्री शुक्रोशवीतवत् तच्छुद्वाभ्यद्रवत् क्रुद्धः जाम्बवान् बलिनां वरः स वै भगवता तेन युयुधे स्वामिनात्मनः पुरुषं प्राकृतं मत्वा कुपितो नानुभाववित् द्वन्द्वयुद्धं सुतमुलं युभयोः विजिगीषतोः आयुधाश्वद्रुमैर्दोर्भिः क्रव्यार्थे शेनयोरिव आसीदष्टाविंशाहम् इतरेतरमुष्टिभिः वज्रनिष्पेषपुरुषैः अविष्टमम् अहर्निशम् कृष्णमुष्टिनी विनिष्पात निष्पिष्टाङ्गोरुबन्धनः क्षीणसत्त्वः स्विन्नगात्रः तमाह अतीव विस्मितः जाने त्वां सर्वभूतानां प्राणोजस्सहो बलम् विष्णुं पुराणपूरुषं प्रभविष्टुं मदीश्वरम् त्वं हि विश्वसृजान्त्रष्टा सृज्यानाम् अपि यच्छ सत् कालकलयतामीशः पर आत्मा तदात्मना यस्येषत् उत्कलितरोषकटाक्षमोक्षैः वर्त्मादिशक्षुभितनक्र तिमिङ्गिलोऽब्धिः सेतुकृत स्वयश उज्ज्वलिता च लङ्का रक्षशिरांसि भुवि पेतुरिषुक्षतानि इति विज्ञातविज्ञानं वृक्षराजानमच्युतः व्याजहार महाराज भगवान् देवकीसुतः अभिमृश्यारविन्दाक्षः पाणिना शङ्करेण तं
कृपया परया भक्तं प्रेम गंभीरया गिरा मणिहेतोरिह प्राप्ता वयं वृक्षपते बिलम् मिथ्याभिशापं प्रव्रजन् आत्मनो मणिनामुना इत्युक्तस्वां दुःखितरं कन्याञ्जाम्बवती मुदार्हणार्थं समनिना कृष्णायोपजहारः दृष्ट्वा निर्गमं शौरेः प्रविष्टस्य बिलं जनाः प्रतीक्ष्य द्वादशाहानि दुःखिताः स्वपुरं ययुः निशम्य देवकी देवी रुक्मिणी आनगदुन्दुभिः सुहृदो ज्ञातयो शोचन् विलात् कृष्णमनिर्गतम् सत्राजितं शपन्तस्ते दुःखिता द्वारकौकसः उपतस्तुः महामायां दुर्गा कृष्णोपलब्धये तेषां तु देवी उपस्थानात् प्रत्याशिषाश्च प्रादुर्बभूव सिद्धार्थः तदारो हर्षयन् हरिः उपलभ्य हृषीकेशमृतम् पुनरिवागतम् सह पत्न्या मणिग्रीवं सर्वे जातमहोत्सवाः सत्राजितं समाहूय सभाराजसन्निधौ प्राप्तिं चाख्याय भगवान् मणिं तस्मै न्यवेदयत् स च अतिव्रीडितो रक्तं गृहीत्वा वाङ्मुखस्ततः अनुतप्यमानो भवनम् अगमत् स्वेन पाप्मना सो अनुध्यायन्त देवाघम् बलवद्विग्रहाकुलः कथं मृजाम्यात्परजः प्रसीदेत् वाच्युतः कथम् किं कृत्वा साधुमख्यं स्यात् न शपेद्वा जनो यथा अदीर्घदर्शनं क्षुद्रं मूढं द्रविणलोलुपं दास्ये दुहितरं तस्मै स्त्रीरत्नं रत्नमेव च उपायोऽयं समीचीनः तस्य शान्तर्न चान्यथा एवं व्यवसितो बुद्ध्या सत्राजिते स्वसुतां शुभां मणिं च स्वयमुद्यम्य कृष्णायोपजहारः तां सत्यभामा भगवान् उपयेमेथा विधे बहुपर्याचितां शीलेन औदार्य गुणान्विता भगवानाहनमणिं प्रतीक्षामो वयं नृप तवास्तां देवभक्तस्य वयं च फलभागिनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरा त्यमन्तकोपाख्यानि षट्पञ्चाशत्तमोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।